मवशक्खा ममाकोतिं वाचस्तस्य मसीमहे रूपमन्नस्य मयश्रेयस्त्रिगतां यशः कर्तवेन प्रजा भूता मयि शम्भव कर्तमा मे कुले मातरं पद्ममालिनी प्रस्थधन्तु सिद्धानि चिक्लेतव समे गृहे देवीं मातरं त्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् त्वां महावह जातवेदो लक्ष्मीमनपगामिनी हिरण्यं प्रभूतं गावदास्योऽस्मान् इन्द्रियं पुरुषानहौ महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्वितमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमः ब्रह्मणे नमो अस्मग्नये जय नमः औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो बृहते करोमि। ॐ शान्तिः